ప్రార్థన చెప్తాము. నేను చెప్పండి. హరి ఓం నమ సదసే నమ శతసస్పదయే నమస్సగీనాం పురోగానాం చక్షుషే నమో దివే నమ పృథివ్యై సప్రస సభాం మే గోపాయ ఏష సభ్యా సభాసదః తాన్ ఇంద్రియావదత్కురు సర్వమాయుర్ ఉపాసతాం సర్వేభ్యః శ్రీవైష్ణవేభ్యో నమః. స్వామినః భవతు పాదమూలే మయా సమర్పితాం ఇమాం సౌవర్ణీం దక్షిణాం కించిదపి యథోక్త దక్షిణామివ తాంబూలంచ స్వీకృత్య అస్య దేవదేవస్య భగవతో వాసుదేవస్య అఖిలాండకోటి బ్రహ్మాండ నాయకస్య అనంద గరుడ విశ్వక్షేణ దివ్య పరివార పరివృతస్య శ్రీ భూమినీల అలమేలవంగ పద్మావతి సమేత వెంకటేశ్వర స్వామి సన్నిధౌ యథాశక్తి శ్రీ సత్యనారాయణ స్వామి వ్రత పూజాం కర్తుం యోగ్యతా సిద్ధిం అనుగ్రహాన. మీ క్షేమం గురించి ప్రార్థన చేసుకోండి. వినా వెంకటేశం ననాథో ననాథ సదా వెంకటేశం స్మరామి స్మరామి హరే వెంకటేశ ప్రసీద ప్రసీద ప్రియం వెంకటేశ ప్రియచ్చ ప్రియచ్చ సర్వమంగళమాంగళ్యే శివే సర్వార్థసాధకే శరణ్యే త్ర్యంబకే దేవి నారాయణే నమోస్తుతే. వక్రతుండ మహాకాయ సూర్యకోటిసమప్రభా నిర్విఘ్నం కురు మే దేవ సర్వకార్యేషు సర్వదా. అక్షరం ఎడం చేతి పెట్టి కుడి చేతి పైన పెట్టుకోండి. చెప్పండి. తదేవ లగ్నం సుదినం తదేవ తారాబలం చంద్రబలం తదేవ విద్యాబలం దైవబలం తదేవ లక్ష్మీపదే తేయంగ్రీగం స్మరామి శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్న ఉపశాంతయే. యస్యత్ విరత వక్త్రాద్య పారిషద్య పరస్తతం విఘ్నం నిఘ్నంతి సదతం విశ్వక్షేణం తమాశ్రయే. హరి ఓం తత్సత్. శ్రీ గోవింద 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 అస్య శ్రీ భగవతః మహాపురుషస్య విష్ణు ఆజ్ఞయా ప్రవర్తమానస్య ఆద్య బ్రహ్మణః ద్వితీయ పరార్తే శ్రీ శ్వేతవరాహ కల్పే వైవస్వత మన్వంతరే అష్టావికం శతతమే కలియుగే ప్రథమపాదే జంబూద్వీపే భారతవర్షే భరతఖండే అమెరికాదేశే పశ్చిమే పార్శ్వే అస్మిన్ వర్తమానే వ్యవకారికః ప్రభవాది షష్ఠి సంవత్సరాణాం మధ్యే ప్లవనామ సంవత్సరే ఉత్తరాయణే శిశిరఋతో ఫాల్గుణమాసే శుక్లపక్షే దశమ్యాం శుభదితో వాసరః స్థిరవాసర యుక్తాయాం ఆరుద్ర నక్షత్ర యుక్తాయాం శ్రీ శుభనక్షత్ర శుభయోగ శుభకరణ ఏవం గుణ సకల శేషేణ విశిష్టాయాం అస్యాం శుభదితో మమ సర్గోత్రం జ్ఞాపనం అచ్యుతగోత్రోద్భవస్య అనురాధా నక్షత్రే వృశ్చిక రాశో జాత్ సుమన్ నామధేయస్య అనురాధానామ్యః నిర్వికానామ్యః సమస్త పరివారస్య సహ కుటుంబస్య దేవగోత్రస్య शतभिषा नक्षत्रे शंगप्पा नामधेयस्य मृगशिरा नक्षत्रे
शोभानाम्न्याः बेबीरायन देवरायन् नामधेयस्य कियान् नामधेयस्य हरितसगोत्रस्य पूर्वफल्गुनक्षत्रे कृष्णमूर्तिनामधेयस्य चित्तानक्षत्रे शोभानाम्न्याः मघानक्षत्रे गणेश नामधेयस्य पूर्वाषाढानक्षत्रे अरुण नामधेयस्य विलिचर्लगोत्रस्य नरसारेड्डी नामधेयस्य इंद्रादेवी नाम्न्याः मैथिली नाम्न्याः वेणुगोपाल रेड्डी नामधेयस्य लक्ष्मीदेवी नाम्न्याः सिन्दूरा नाम्न्याः वैष्णवी नाम्न्याः भार्गवा नामधेयस्य कौण्डिन्यगोत्रस्य किरण कुमार नामधेयस्य धनिष्ठानक्षत्रे मणिमाधवी नाम्न्याः पुनरसु नक्षत्रे विजय नामधेयस्य उत्तराषाढानक्षत्रे अदिति गायत्री नाम्न्याः अन्नपूर्णा नाम्न्याः शुभगोत्रस्य शुभनक्षत्रे अरुण नामधेयस्य गौतमसुगोत्रस्य पूर्वफल्गुनक्षत्रे श्रीनिवास नामधेयस्य वृषभि नक्षत्रे श्रीशा नाम्न्याः पूर्वाषाढानक्षत्रे श्रीकृष्णा नामधेयस्य पूर्वाभाद्रा श्रीकर नामधेयस्य विष्णुगोत्रस्य रोहिणी नक्षत्रे रामस्वामी नामधेयस्य उत्तरफल्गुनक्षत्रे सौम्या नाम्न्याः मघानक्षत्रे श्रीनाथ नामधेयस्य कृतिका नक्षत्रे लक्ष्मी नाम्न्याः अत्रिगोत्रस्य शुभनक्षत्रे गुरुराज नामधेयस्य शुभनक्षत्रे सरिता नाम्न्याः काश्यपगोत्रस्य स्वातिनक्षत्रे सुमती नाम्न्याः हस्तानक्षत्रे शरत् नामधेयस्य हस्तानक्षत्रे शरण्या नाम्न्याः आत्रेयगोत्रस्य अनुराधनक्षत्रे श्रीनिवासमूर्ति नामधेयस्य मूलानक्षत्रे पद्मजा किरण्मयी नाम्न्याः शतभिषानक्षत्रे व्यास गौतम मोहन कृष्ण नामधेयस्य भरणिनक्षत्रे विक्रम शिवचक्री नामधेयस्य स्वातिनक्षत्रे अन्नपूर्णा नाम्न्याः समस्तपरिवारस्य कश्यपगोत्रोद्भवस्य अपराजिता नाम्न्याः समस्तपरिवारस्य बन्धुमित्रसहकुटुम्बस्य क्षेम धैर्य वीर्यविजय अभय आरोग्य ऐश्वर्य अभिवृद्धि सिद्ध्यर्थं धर्मार्थ काममोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं सकल सौभाग्य सिद्ध्यर्थं पुत्रपौत्र अभिवृद्धि सिद्ध्यर्थं श्री सत्यनारायण स्वामी कृपाकटाक्ष सिद्ध्यर्थं प्रार्थना पूर्ति सिद्ध्यर्थं यथाशक्ति श्री सत्यनारायण स्वामी व्रत पूजा आचार्य मुखेन कारयिष्ये तदंगं निर्विघ्नेन परिशम अवाप्ति सिद्ध्यर्थं आदौ श्री महागणपति पूजां तदंगं कलश पूजां गणपत्यादि पंचलोक पालक पूजां आदित्यादीनां नवानां ग्रहाणाम् आनुकूल्यता सिद्ध्यर्थं आदित्यादि नवग्रहदोष परिहारार्थं दृष्टिदोष परिहारार्थं आदित्यादि नवग्रह पूजानन्तरम् अष्टदिक्पालक पूजां पुरस्तर श्री महालक्ष्मी रमा समेत सत्यनारायण स्वामी व्रत पूजां आचार्यमुखेन कारयिष्ये अक्षन्तल जनयन् good ॐ गणानां द्वा गणपतिगं हवामहे कविं कवीनाम् उपमस्त्रवत्तमम् you can sit down ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः शीतसादनं श्री महागणपतये नमः
ध्यायामि आवागयामि महागणपतये नमः आसनं समर्पयामि महागणपतये नमः अर्घ्यं समर्पयामि महागणपतये नमः आदयोः आद्यं समर्पयामि आचमनीयं समर्पयामि स्नानं समर्पयामि स्नानानन्तरम् आचमनीयं समर्पयामि वस्त्रार्थम् उपवीतार्थम् आभरणार्थं यज्ञोपवीतार्थम् अक्षतां समर्पयामि दिव्यपरिमल गन्धं हरिद्राचूर्णं कुङ्कुमाचूर्णं समर्पयामि सौभाग्यद्रव्यं कुङ्कुमाचूर्णं समर्पयामि पुष्पाणि पूजयामि ॐ सुमुगाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णिकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः धूमकेतवे नमः गणाध्यक्षाय नमः बालचन्द्राय नमः वक्रतुण्डाय नमः हेरम्बाय नमः स्कन्दपूर्वजाय नमः श्री महागणपतये नमः नानाविध परिमल पत्रपुष्पाणि समर्पयामि परिमल धूपम् आग्रापयामि दशाङ्गं कुङ्कुलोधूपं सुगन्धं च सुमनोहरं विलेपनं सुरश्रेष्ठ धूपोऽयं प्रतिगृह्यताम् परिमल धूपम् आग्रापयामि प्रत्यक्ष दीपं दर्शयामि फलं कदलीफलं निवेदयामि ॐ भूर्भुवत्सवः तत्सत् पितर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ प्राणाय स्वाहा अपानाय स्वाहा ज्ञानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा ब्रह्मणिमात्मा अमृतत्वाय कदलीफलं निवेदयामि मंत्रपुष्पं स्वर्णपुष्पं समर्पयामि कर्पूरमङ्गल नीराञ्जनं दर्शयामि योपां पुष्पं वेद पुष्पवान् प्रजावान् ऋतुमान् भवति चन्द्रमा पापां पुष्पं पुष्पवान् प्रजावान् ऋतुमान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति राजाधिराजाय प्रतज्ञताजिने नमो वयं वै श्रवणाय कुर्महे अमे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः निराञ्जनानन्तरम् आचमनीयं समर्पयामि सर्वेषां भक्तानां श्री महागणपतिकृपाकटाक्षफलसिद्धिरस्तु भद्रं कर्णेमि शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तृष्टभागं तत्तनोभिः विषयमयेव इदं यदायुः स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्ताक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु ॐ शान्ति शान्ति शान्तिः यमानस्य महागणपतिप्रसाद सिद्धिरस्तु పెట్టుకొని తలకి పూ పెట్టుకోండి వాళ్ళు కూడా ఇచ్చి చెప్పండి కలశస్య ముఖే విష్ణు కంఠే రుద్ర సమాశ్రితః మూలే తత్ర స్థితో బ్రహ్మ అని బొట్టు పెట్టుమా తత్ర స్థితో బ్రహ్మ మధ్యే మాతృగణాః సముత్రతః కుక్షోతు సాగరः సప్తద్వీపే వసుంధరా
ऋग्वेदो यजुर्वेदो सामवेदो अथर्वणः अङ्गैश्च सहिता सर्वे कलशाम्बु समाश्रितः गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी तीर्थेऽस्मिन् सन्निधिं गुरु आयान्तदेव पूजार्थं दुर्दक्षय कारकः अस्मिन् कलशे सकल तीर्थाधिपतिं वरुणं पुण्डरीकाक्षं ध्यायामि आवाहयामि। ओम इमं मे वरुणाद्रुदेकवमध्याचमणिया त्वामवत्तुराचके तत्त्वायामि ब्रह्मणावन्दमानः तदाते जमानो विर्भके अकेडमानो वरुणेकभूतिके वरुणकंतमानः आयुप्रमोषीः अस्मिन् कलशे सकल तीर्थाधिपतिं वरुणं पुण्डरीकाक्षम् आवाहयामि। ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। अस्मिन् कलशे श्री महालक्ष्मी रमा समेत वीरवेङ्कट श्री सत्यनारायण स्वामिने नमः। आगश्च आगश्च आवाहयामि। आवाहित सत्यनारायण स्वामिने नमः। आसनं रत्नसिंहासनं अक्षतां समर्पयामि। अर्घ्यं वाद्यं आचमनीयं समर्पयामि। परिमल धूपं प्रत्यक्ष दीपं दर्शयामि। फलं कदलीफलं निवेदयामि। ओम भूर्भुवस्सुवः प्राणाय स्वाहा अपानाय स्वाहा ज्ञानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा ब्रह्मणिमात्मा अमृतत्वाय निवेदनानन्तरम् आचमनीयं समर्पयामि। मन्त्रपुष्पं वर्णपुष्पं समर्पयामि। कर्पूरमङ्गल नीराञ्जनं दर्शयामि। ओम साध्यं त्रिवर्ति संयुक्तं वह्निना योजितं मया दीपं विधान निवेश समलौक्यं विवर्तय। कर्पूरमङ्गल नीराञ्जनं नीराञ्जनानन्तरम् आचमनीयं समर्पयामि। सत्यनारायण स्वामिने नमः। स्थापयामि पूजयामि। गणपत्याति पंचलोक पालक देवताभ्यो नमः। सांगं सायुधं सवाहनं स्वशक्ति पत्नीपुत्र परिवार समेतं महागणपतिं लोकपालं विष्णुं लोकपालं ब्रह्माणं लोकपालं पतिपुत्र परिवार समेतं गौरीं लोकपालं रुद्रं लोकपालं ध्यायामि आवाहयामि। गणपत्यादि पंचलोक पालक देवताभ्यो नमः। स्थापयामि पूजयामि। नवग्रह देवताभ्यो नमः। अस्मिन् मण्डले अधिदेवता प्रत्यधिदेवता सहिताय सूर्यग्रहम् आगश्च आगश्च सूर्यग्रहं रक्तवर्णं रक्तगन्धं रक्तपुष्पं रक्तमाल्यां भरधरं रक्तच्छत्र ध्वजरथ पदाकादि शोभितम् अस्मिन् ग्रहमण्डले मध्ये वर्तुलाकारमण्डले गोधूम धान्योपरि भगवन्तं सूर्यग्रहम् आगश्च आगश्च आवाहयामि स्थापयामि पूजयामि। चन्द्रग्रहाय नमः। अस्मिन् मण्डले अधिदेवता प्रत्यधिदेवता सहिताय चन्द्रग्रहम् आगश्च आगश्च चन्द्रग्रहं श्वेतवर्णं श्वेतगन्धं श्वेतपुष्पं श्वेतमाल्यां भरधरं श्वेतच्छत्र ध्वजरथ पदाकादि शोभितम् अस्मिन् ग्रहमण्डले सूर्यग्रहश्च आग्नेयदिग्भागे तण्डुलधान्योपरि भगवन्तं चन्द्रग्रहम् आगश्च आगश्च आवाहयामि।
अंगारग्रहाय नमः अस्मिन् मण्डले अधिदेवता प्रत्यधिदेवता सहिताय अंगारग्रहम् आगश्च आगश्च अंगारग्रहं रक्तवर्णं रक्तगन्धं रक्तपुष्पं रक्तमाल्यं भरधरं रक्तच्छत्र ध्वजरथ पताकादि शोभितम् अस्मिन् ग्रहमण्डले सूर्यग्रहश्च दक्षिणदिग्भागे राजमाश धान्योपरि भगवन्तम् अंगारग्रहम् आगश्च आगश्च आवाहयामि स्थापयामि पूजयामि बुधग्रहाय नमः सूर्यग्रहश्च ईशान्यदिग्भागे मुक्तधान्योपरि भगवन्तम् बुधग्रहम् आगश्च आगश्च आवाहयामि सूर्यग्रहश्च उत्तरदिग्भागे चनकधान्योपरि भगवन्तम् बृहस्पतिग्रहम् आगश्च आगश्च आवाहयामि स्थापयामि पूजयामि सूर्यग्रहश्च पूर्वदिग्भागे राजमाश धान्योपरि भगवन्तम् शुक्रग्रहम् आगश्च आगश्च आवाहयामि सूर्यग्रहश्च पश्चिमदिग्भागे तिलधान्योपरि भगवन्तम् शनैश्चरग्रहम् आगश्च आगश्च आवाहयामि स्थापयामि पूजयामि शनि सूर्यग्रहश्च निरुदिग्भागे माषधान्योपरि भगवन्तम् राहुग्रहम् आगश्च आगश्च आवाहयामि सूर्यग्रहश्च वायव्यदिग्भागे कुलुत्तधान्योपरि भगवन्तम् केतुग्रहम् आगश्च आगश्च आवाहयामि स्थापयामि पूजयामि आदित्यादि नवग्रह देवताभ्यो नमः स्थापयामि गन्धपुष्प धूपदीप निवेदनादि समस्त राजोपचार पूजां समर्पयामि आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्र शनिभ्यश्च राघवे केतवे नमः आदित्यादि नवग्रह देवताभ्यो नमः कर्पूरमंगल नीराञ्जनं दर्शयामि ओम सर्वस्याप्ते सर्वस्य सर्वमेव तेनाप्नोति सर्वं जयति आदित्यादि नवग्रह देवताभ्यो नमः कर्पूरमंगल नीराञ्जनं दर्शयामि नीराञ्जनानन्दन आचमनीयं समर्पयामि सर्वेषां भक्तानाम् आदित्यादि नवग्रह देवता कृपा कटाक्ष फलसिद्धिरस्तु स्थापयामि पूजयामि इमानच गोत्रस्य शुभगोत्रस्य श्रीनिवासरेड्डी नामधेयस्य शुभगोत्रस्य सुमन्मट्ट नामधेयस्य शुभगोत्रस्य नरेश कुमार नामधेयस्य समस्त परिवारस्य कुटुम्बस्य क्षेमस्थैर्य वीर्य विजय अभयारोग्य ऐश्वर्याभिवृद्ध्यर्थं यथाशक्ति श्री सत्यनारायण स्वामी पूजा आचार्य मुखेन कारयिष्ये इंद्रादि अष्टदिग्बालक देवताभ्यो नमः साङ्गं सायुधं सवागनं सशक्ति पत्नीपुत्र परिवार समेतम् इंद्राय नमः अग्नये नमः यमाय नमः निरुदे नमः वरुणाय नमः वायवे नमः कुबेराय नमः ईशानाय नमः मध्ये श्री महालक्ष्मी समेत सत्यनारायण स्वामिने नमः स्नानासनं स्थापयामि पूजयामि स्नानासनं समर्पयामि दन्तधावनं समर्पयामि जिह्वालेपनं समर्पयामि कण्डूषं समर्पयामि हस्तमुखपादचार्य समर्पयामि ओम सहस्रशीर्षा पुरुषः
सहस्राक्ष सहस्रपाद तपोभिं विश्वतो भृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवैदकं सर्वं यद्भूतं यत्यभूयम् उदामृतत्वस्येथानः यदन्नेनातिरोगति एतावानत्यमहिमा अदोऽध्यायागुच्च पूरुषः अदोऽत्स विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्दूतैः पुरुषः अदोऽत्येहववात् पुनः ततो विश्वं व्यक्रामतु सासनानसने अपि तस्मात् विराटजायत विराजो अधिपूरुषः स्वजातोऽत्यरिच्यत पश्चात् भूमिमतो पुरः यत्पुरुषेण हविषा देवायज्ञमदन्वद वसन्तो अस्यासीदाज्यम् ग्रीष्मयुत्मत्सरद्दभिः सप्तास्यासंवरितयः त्रिसप्ततमिदः कृताः देवायज्ञं दन्वानाः अबद्धन् पुरुषं वसं तन्यज्ञं वर्गिषि प्रोक्षन् पुरुषं जातमकृतः येन देवायजन्त साद्या ऋषयश्चये तस्मादिज्ञा सर्ववृतः रजसामानिजज्ञरे सन्ताकं सजज्ञरे तस्मात् यजस्तस्मादजायत तस्मादस्मादजायन्त ये केजोपयाततः गावो गजज्ञरे तस्माज्जाता अजावयः यत्पुरुषं यददुः कथिता व्यकल्पयन् मुखं किमत्यगौ बाहू रावुरूपादाच्चेदे ब्राह्मणोऽस्यमुखमासीत् बाहुराजन्यकृतः ऊरो ददत्य यद्वैस्यः पद्भ्यागं सूत्रो जायत चन्द्रमा मनदो जातः चक्षुः सूर्यो जायत मुखादिन्द्रस्याग्निश्च प्राणाद्वायुरजायत नाभ्यातीदन्तरिक्षं श्रीविष्णोद्यौ समवर्तत मध्याम्बोमिर्दस्रोत्रात् तदा लोकागमकल्पयन् वेदागमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदन् यदा ते दाता पुरस्ताद्यमुदा जगार चक्रप्रविद्वान् प्रतिदस्ततस्रः तमेवं विद्वानमृत इह भवति नान्यपन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते गणागं महिमानस्तजन्ते यत्र पूर्वे साध्यात् सन्ति देवाः हरिः ओम् सत्यनारायण स्वामिने नमः स्नानानन्तरम् अलङ्कारासनं समर्पयामि देवसूक्त समायुक्ते यज्ञसाम समन्विते स्वरवर्ण प्रते देव वासति प्रतिगृह्यतां वस्त्रार्थम् उपवीतार्थम् आभरणार्थं यज्ञोपवीतार्थम् अक्षतां समर्पयामि दिव्यपरिमल गन्धं समर्पयामि हरिद्राचूर्णं कुङ्कुमाचूर्णं समर्पयामि पुष्पाणि पूजयामि
ॐ नारायणाय नमः पादौ पूजयामि शेषदायिने नमः पुल्पो पूजयामि कालस्वरूपिणे नमः जङ्गे पूजयामि कमलनाभाय नमः नाभिं पूजयामि लक्ष्मीं विलद्वक्षसे नमः वक्षस्थलं पूजयामि अङ्गरादिं हस्ताय नमः हस्तान् पूजयामि चतुर्भागवे नमः भागं पूजयामि श्रीकण्ठाय नमः कण्ठं पूजयामि चन्द्रमुखाय नमः मुखं पूजयामि सत्यवाचे नमः वक्त्रं पूजयामि अविन्दुलोचनाय नमः नासिकां पूजयामि सर्वव्यापिने नमः शिरसा पूजयामि श्री सत्यनारायण स्वामी प्रीत्यर्थम् अष्टोत्तर शतनामावली पूजां करिष्ये ॐ केशवाय नमः ॐ नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः श्री सत्यदेवाय नमः सत्यात्मने नमः सत्यपुरुषाय नमः सत्यनादाय नमः सत्यसाक्षिणे नमः सत्ययोगाय नमः सत्यज्ञानाय नमः सत्यज्ञानप्रियाय नमः सत्यनिधये नमः सत्यसंभवाय नमः सत्यप्रभवे नमः सत्येश्वराय नमः सत्यकामिने नमः सत्यकल्पाय नमः सत्यपवित्राय नमः सत्यमङ्गलाय नमः सत्यप्रजापतये नमः सत्यविक्रमाय नमः सत्यसिद्धाय नमः सत्याच्युताय नमः सत्यवीराय नमः सत्यभोगाय नमः सत्यधर्माय नमः सत्यक्रजाय नमः सत्यसन्तुष्टाय नमः सत्यवराहाय नमः सत्यपरायणाय नमः सत्यपूर्णाय नमः सत्यौषधाय नमः सत्यशाश्वताय नमः सत्यप्रवर्तनाय नमः सत्यविभवे नमः सत्यज्येष्ठाय नमः सत्यश्रेष्ठाय नमः सत्यविक्रमिणे नमः सत्यधन्विने नमः सत्यमेधाय नमः सत्यधीराय नमः सत्यक्रतवे नमः सत्यकलाय नमः सत्यवत्सलाय नमः सत्यवासवे नमः सत्यमोहाय नमः सत्यरुद्राय नमः सत्यब्रह्मणे नमः सत्यामृताय नमः सत्यवेदांगाय नमः सत्यसदुरात्मने नमः सत्यभोक्त्रे नमः सत्यशुचाय नमः सत्यार्चिताय नमः सत्येन्द्राय नमः सत्यसंकाय नमः सत्यस्वर्गाय नमः सत्यनियमाय नमः सत्यवेदाय नमः सत्यवेद्याय नमः सत्यपीयूषाय नमः सत्यमायाय नमः सत्यमोहाय नमः ओं सत्यसुरानन्दाय नमः सत्यसागराय नमः सत्यतपसे नमः सत्यसिंहाय नमः सत्यमृगाय नमः सत्यलोकपालकाय नमः सत्यस्थिराय नमः सत्यौषधाय नमः सत्यदिग्बालकाय नमः सत्यधनुर्धराय नमः सत्यभुजाय नमः सत्यवाक्याय नमः सत्यगुरवे नमः सत्यज्ञायाय नमः सत्यसाक्षिणे नमः सत्यसम्मृदाय नमः सत्यवर्णये नमः सत्यवायवे नमः
सत्यशिक्षराय नमः सत्यानन्दाय नमः सत्यनिरजाय नमः सत्यश्रीपादाय नमः सत्यगुह्याय नमः सत्योदराय नमः सत्यहृदयाय नमः सत्यकमलाय नमः सत्यनालाय नमः सत्यहस्ताय नमः सत्यबाहवे नमः सत्यजुह्वाय नमः सत्यमुख्याय नमः सत्यदंष्ट्राय नमः सत्यनासिकाय नमः सत्यस्तोत्रे नमः सत्यचक्षुषे नमः सत्यशिरसे नमः सत्यमुकुटाय नमः सत्याम्बराय नमः सत्याभरणाय नमः सत्याच्युताय नमः सत्यश्री वल्लभाय नमः सत्यगुप्ताय नमः सत्यधृताय नमः सत्यभामा रथाय नमः सत्यग्रह रूपिणे नमः सत्यनारायण स्वामी देवताभ्यो नमः। अष्टोत्तर सतनामावली पूजां समर्पयामि। सत्यनारायण स्वामिने नमः। परिवार देवताभ्यो नमः। परिमल धूपम् आग्रापयामि। ओम दशांगं मंगलोदूपं सुगन्धं च सुमनोहरं कपिलाकृतसंयुक्तं धूपोऽयं प्रतिगृह्यतां दूरदूरवन्तं धूर्यञ्जो आत्मान् दोर्यं वयं दूर्वामहाउद्दीप्य च जातवेद अग्नं निरुर्यं मम असूगस्य मह्यमावगजीवनं च दिशो दधा। सत्यनारायणस्वामिने नमः। प्रत्यक्षदीपं दर्शयामि। अवसरार्थं कदलीफलानि निवेदयामि। ओम भूर्भुवस्सुः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। देवसवितः प्रसवास्तेन अर्षिञ्जामि। ओम प्राणाय स्वाहा बाणाय स्वाहा व्यानाय सोदानाय सुरमानाय स्वाहा ब्रह्मणे सुनिवासाय कदलीफलानि निवेदयामि। निवेदनानन्तरमाचमनीं समर्पयामि। सत्यनारायण स्वामिने नमः। भूहीबल समायुक्तं नागवल्ली फलैर्दं कर्पूर्ण चूर्णसंयुक्तं ताम्बूलं प्रतिगृह्यतां ताम्बूलार्थम् अक्षतानोर्पयामि। नृत्यं प्रदर्शयामि। गीतं श्रावयामि। चामरं बीजयामि। आन्दोलिकां समर्पयामि। सत्यनारायण स्वामिने नमः। कर्पूरमंगल नीरांजनं दर्शयामि। लेंడి చెప్పండి। ఎన్మయా భక్తియుక్తేన పత్రం పుష్పం ఫలం జలం నివేదనం చ నైవేద్యం తద్గృహాన్ అనుగమ్యయ మంత్రహీనం క్రియాహీనం భక్తిహీనం జనార్దన యద్భూజితం మయా దేవ పరిపూర్ణం తదస్తుతే అమోఘం పుండరీకాక్షం నరసింహం దైత్యదూతనం ఋషికేశం జగన్నాథం వాగీశం వరదాయకం గుణత్రయం గుణాతీతం గోవిందం గరుడధ్వజం జనార్దనం జనాతీతం జానకి వల్లభం హరిం ప్రణమామి సదా భక్త్యా నారాయణ మజపరం దుర్గమే విషమే ఘోరే శత్రుభిః పరిపీడితే నిస్తారస్య సర్వేషు సదానిష్ట మయేషు చ నామాంతేతాని సంకీర్త్య ఈప్సితం ఫలమాప్నుయాత్। సత్యనారాయణం దేవం వందేహం కామదం ప్రభుం లీలయా విదదం విశ్వం ఏన తస్మై నమో నమః। సత్యనారాయణ స్వామినే నమః। ప్రదక్షిణ సాష్టాంగ నమస్కారాన్ సమర్పయామి। యాని కాని చ పాపాని జన్మ జన్మాంతర కృతాని చ తాని దాని వినశ్యంతి। ప్రదక్షిణ పదే పదే ఆపోహం
पापकर्माहं पापात्मा पागिसम्भवः त्राहि मां कृपया देव शरणागत वत्सल अन्यदा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षो जनार्दन साष्टांग नमस्कारान् समर्पयामि ओम सतमानं भवतु तदाय पुरुष सतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति दीर्घायुष्यमस्तु నిరుడు చేసుకోవచ్చు ఎందుకు కూర్చుంటే సత్యనారాయణ స్వామినే నమః ప్రదక్షిణ సాష్టాంగ నమస్కారాన్ సమర్పయామి ఏకదా నైమిషారణ్యే ఋషే సౌనకాదయః అప్రేత్య ముని సూదం పౌరాణికం ఖలు ఋషి ఉవాచ తేన సర్వం ద్రోతమిచ్చామః కథయస్వ మహామునే సూత ఉవాచ జ్ఞానానందమయం దేవం నిర్మలం వేసుకోవాలా జస్ట్ వేసుకుంటే చాలా మైక్ అంతనా ఓ కథ చెప్తున్నాను ఓకే చాప్టర్ 1 Shanuka and 88,000 other rishis assembled at the forest of Naimisharanya and asked Maharishi Suta, the narrator of the Purana, O Maharshi, please tell us how mankind can attain salvation. Maharishi Suta answered, even Narada Muni had asked Lord Vishnu, the consort of Lakshmi, the same question. Let me repeat what Lord Vishnu told Narada. Please listen carefully. Narada, during one of his regular journeys to various worlds, came to the earth. There he saw people suffering as a result of their past deeds. To remove their suffering and offer salvation, Narada traveled to Vishnuluka and found Lord Vishnu adorned with conch, chakra, gada and lotus in his 4 hands and a garland around his neck. Narada spoke humbly, O Supreme Lord, the Savior of the destitute and the troubled, I surrender at thy feet. Lord Vishnu greeted Narada and asked, tell me what you want and I will fulfill your wishes. Narada replied, O Bhagwan, people on earth are suffering in many ways as a result of their past sinful deeds. Please bestow thy grace and reveal to me as to how they can be helped. Lord Vishnu replied, mankind can rid itself of all its sorrows by performing a puja called Satyanarayana Puja. This puja, when performed according to religious rites, will bring happiness, peace of mind, and wealth in this life and salvation beyond. On hearing this, Narada was filled with joy and addressed Lord Vishnu, O Lord, in your infinite grace, please tell me the details of the puja that you have just mentioned, how and when to perform it, and who has performed it before. Lord Vishnu answered, this puja can be performed on a full moon day. One must invite his friends and relatives and perform the puja with devotion, offering fruits, ghee, milk, curd, butter, wheat flour, sugar, and honey to God. After the puja is completed, he must read the story of Lord Satyanarayana and then distribute prasadam to everyone. The puja thus performed will bring fulfillment of one's wishes. Particularly in Kali Yuga, this puja can bring contentment. Chapter 2. Maharshi Suta continued addressing the assembled rishis. O rishis, I will now tell you who have all observed the Satyanarayana Vrata in the past. Once there lived a very poor Brahmin in the beautiful city of Kasi. Plagued by acute hunger, he used to wander about in search of food. Lord Vishnu took the form of an old man, appeared before the poor Brahmin and asked, friend, why are you wandering aimlessly? The Brahmin replied, sir, I am a very poor man, unable to bear this passes of hunger. I beg for alms.
Sir, if you know a way out of this misery, please tell me. Lord Vishnu, who was in the guise of an old man, replied, O Brahmin, Lord Satyanarayana grants the wishes of all his devotees and removes the sorrows. So you should perform his puja and reap its benefits. Lord Vishnu then explained the details of the Satyanarayana Vrata to the Brahmin and disappeared. The poor Brahmin resolved to perform the puja. After a sleepless night, he got up early in the morning and went to beg for alms. His mind fixed only on one thing, namely the puja. That day he got a lot of money with which he bought fruits, milk, curd and honey and performed the puja with his friends and relatives. With Lord Satyanarayana's grace, he shed his poverty and lived a contented life. Every month on the full moon day, he performed the puja and finally attained moksha, salvation. Maharshi Suta continued, one day when this Brahmin from Kasi was observing Satyanarayana Vrata, a woodcutter entered his house and asked for water. Seeing the Brahmin performing the puja, the woodcutter inquired about the puja. The Brahmin, who had been bestowed with Lord Vishnu's grace, spoke, this is called Satyanarayana Vrata. One who observes the Vrata will be blessed by the Lord. I myself have been bestowed with wealth. The woodcutter was delighted to hear this. He learned the proper way to perform the puja, ate the prasad that was offered, and went his way. With Lord Satyanarayana in his mind, the woodcutter resolved that he would observe the vrata with whatever he was going to earn by selling firewood that day. He went to that part of the city where rich people lived, sold the firewood, and made twice the normal profit. Pleased with his luck, the woodcutter bought bananas, sugar, ghee, milk, curd, honey, and wheat flour, and performed the Satyanarayana puja with his friends and relatives. By Lord Satyanarayana's grace, he too acquired enough wealth, lived comfortably, and finally attained moksha. Chapter 3 Maharshi Sutta continued. O best of ascetics, I will now tell you the story further. In the in the olden days, there lived a wise king by the name of Ulkamukha. He had mastered all his senses and always spoke the truth. He used to go to the temple every day and offer gifts to the Brahmin. His lotus-faced wife was a pure and pious woman. One day the royal couple was performing Satya, Satya, Satyanarayana Puja at the banks of the river Bhadrashila. At that time, a merchant called Sadhu Silbi. Seeing the king perform some puja, Sadhu stopped his boat, got up, and addressed the king humbly. Oh, king, would you kindly tell me what you are doing with such devotion and concentration? The king replied, Oh, Sadhu, I have no children. In order that I may be blessed with children, I am worshipping the Lord Almighty Satyanarayana. On, hear, on hearing this, Sadhu spoke humbly. Oh, king, please tell me how I have to perform the puja. I would like to observe the vrata, as I too have no children. The king told him all the details. Sadhu returned home with great joy, told his wife that they should perform the Satyanarayana puja, which will fulfill their desire to have children. He then resolved to perform the puja after the child was born. By divine grace, Sadhu's wife Leelavati was soon conceived, and in due course gave birth to a beautiful girl who was named Kalavati. One day, Leelavati reminded her husband of his promise to perform the Satyanarayana puja. Sadhu told his wife that he would do the puja at the time of his daughter's wedding and got busy with his work. In the meantime, Kalavati grew up and blossomed into a lovely girl. Sadhu sent messengers to find a suitable bridegroom for his daughter. One of the messengers found a good-natured and handsome boy in the Vaishya family from Kachan Nagar.
Sadhu found the boy to be a suitable match for his daughter and celebrated her marriage with great pomp and show. But Sadhu completely forgot the Satyanarayana Puja, and the Lord placed a curse on Sadhu. Then one day, Sadhu went on a business trip with his son-in-law. He stopped a train in Ratnapur, which was ruled by King Chandraketu. During the time he was in Ratnapur, some thieves robbed the king's treasury and were running away. The king's soldiers followed them at hot pursuit. The frightened thieves threw all the things they had robbed near Sadhu and his son-in-law and escaped. Finding the things of the king's treasure near Sadhu and his son, the king's soldiers thought that they were arrested them and brought them before the king. The king ordered them to be chained and thrown into. Because of Lord's Maya, nobody even listened to what Sadhu had to say in his defense. King Chandraketu also confiscated all their merchandise. Lord Satyanarayana's curse did not even spare for Sadhu's wife. Some robbers broke into her house, and Leelavati lost everything. One day, Kalavati was very hungry and went out of the house. She wandered here and there, stopped at the house where Satyanarayana Puja was being performed. She stayed at the place until the puja was finished and ate the prasad that was offered. When she reached home, it was very late in the night. Leelavati asked her where she had been. Kalavati told her mother that she was listening to Satyanarayana Katha in somebody's house. Leelavati at once remembered her husband's promise to perform the puja and resolved to observe the Satyanarayana Vrata herself. She collected all her relatives and friends, prayed to Lord Satyanarayana to forgive their sins. Lord Satyanarayana was pleased with Leelavati's prayers. He appeared before King Chandraketu in his dream and told him to release the two merchants from prison as they were not the real thing. If the king failed to do so, Lord Satyanarayana warned that his kingdom, wealth, and children would all disappear. Next morning, the king sold his concerns about his dream. He ordered Sadhu and his son-in-law to be released and brought before him. The latter were frightened and stood before the king with bowed heads. The king talked to them gently and said, "You two have suffered greatly because of your fear, but now there is nothing to fear." The king returned their merchandise, gave them new clothes and gifts, and bade them goodbye. Chapter. Chapter 4. Sadhu and his son-in-law loaded their boat with the riches given to them by the king and sailed homewards. Lord Satyanarayana wanted to test Sadhu further. He took the form of an ascetic with a trident, appeared before Sadhu and asked him what he was carrying in his boat. Without realizing that the ascetic was indeed Lord Satyanarayana in disguise, Sadhu laughed mockingly and said, "You Brahmin, you were thinking of stealing my things? We do not have any valuables in the boat except leaves and creeper plants." Whereupon Lord Satyanarayana replied, "O Sadhu, so be it." The god then departed in a great haste and stood by the seashore. When Sadhu went into his boat, he discovered to his horror that the boat was filled with leaves and creeper plants, just as he had falsely told the ascetic. Sadhu swooned at the sight, but revived by his son-in-law, who spoke, "This must be the curse of the ascetic. He must be a mystic. Let us go to him and ask for his forgiveness." The two merchants went to the seashore where the ascetic was meditating. They fell on his feet and repeatedly begged for his forgiveness. Pleased by Sadhu's devotion, the Lord said, "Sadhu, do not weep. You suffer because you have broken your promise time and again." On hearing this, Sadhu prayed to God, "O Lord, even Brahma and other devas drowned in your Maya cannot comprehend your various forms completely. How can I, with my limited ability, comprehend your various forms? I pray
according to my limited knowledge. Please show me your true form and bless me. Upon hearing this, God was pleased and granted his wishes by restoring his merchandise in the boat and disappeared. The two merchants then joyfully sailed homewards. On reaching their hometown, they sent a messenger to their wives to inform them of their safe arrival. At that time, Leelavati and Kalavati were performing Satyanarayana Puja. Leelavati quickly finished the puja and asked her daughter to do so. She then hurried to the seashore to meet her husband. Kalavati, in her eagerness to meet her husband, forgot to eat the prasad and rushed to the seashore. This action of hers angered Lord Satyanarayana. He caught the boat. He caused the boat and her husband to drown in the sea. Not finding her husband, Kalavati started weeping. All were wonderstruck and frightened. Sadhu was at a loss to know what to do. Thinking that it was Lord Satyanarayana's Maya, he announced to everybody that he would perform Satyanarayana Puja and prayed to Lord Satyanarayana again and again. At this, Lord Satyanarayana, the savior of sinners, was very pleased and said, "O Sadhu, your daughter did not eat the prasad in her haste to see her husband, and so I made him and his boat disappear. Let her go home and take the prasad and return." On hearing this, Kalavati rushed home and ate the prasad. When she returned to the seashore, she found to her joy her husband and the boat. Then Sadhu returned home happily with his relatives, performed Satyanarayana Puja on every full moon day. With God's grace, he enjoyed all the comforts in this world and finally attained salvation. Last chapter. Maharshi Suta continued. Once there was a king called Tungadhvaja who underwent a lot of misery because he refused the Satyanarayana Prasad. One day after hunting, he was resting under the tree. Cowherds were happily performing Satyanarayana Puja nearby. The king, in vanity, refused the prasad they offered. When he reached his palace, he found that his kingdom, all his sons, his wealth, and everything has disappeared. Then it occurred to him that Lord Satyanarayana was probably angry with him. He went back to the cowherds, prostrated himself before Lord Satyanarayana, and performed the puja with great devotion. The Lord showered the blessings, and the king regained everything he had lost earlier. He lived happily and reached Vaikuntha after his death. Maharshi Suta said, "O holy man, I have narrated to you Satyanarayana Katha, which was originally told by Lord Vishnu to Narada Muni. By observing this vrata, mankind can attain salvation. In this Kali Yuga, observance of this vrata can lead to gratification of one's wishes." Thus ended the narration of Maharshi Suta, after which Shaunaka and his rishis returned to their respective places. भगवदाज्ञया भगवत्कैङ्कर्य रूपं सत्यनारायण स्वामी प्रीत्यर्थं यथाशक्ति पुनर्पूजां करिष्ये पुनर्पूजार्थं ये गन्ताक्षत पत्रपुष्प धूपदीप निवेदनादि समस्त राजोपचार पूजां अक्षतां समर्पयामि। सहस्रशीर्षं देवं विश्वाक्षं विश्वसम्भवं विश्वं नारायणं देवमक्षरं परमं प्रभं विश्वतः परमान् नित्यं विश्वं नारायणगं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्याग्नेश्वरगं शाश्वतकं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरं ब्रह्मतत्त्वं नारायणपरः नारायणपरो ज्योतिरात्मा नारायणपरः दृश्यगं दृश्यते तत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगं समुद्रेन्द्रं विश्वसम्भवं पद्मकोशप्रतीघातकं हृदयं जाग्रतोमुखम् अतो नित्याविदत्यां दिनाभ्यामुपरितिष्ठति हृदयं तद्विजानीयाद् विश्वस्यायतनं महत् सन्दतकं शिराभिस्थूलं वत्यागतसन्निभं तस्यान्ते सुचिरकं सूक्ष्मिन् तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वास्तिर्विश्वतोमुखः शोग्रविदं दिष्टन्नाहाचरमरकविः सन्दापयते सन्देवमाहातलमगत्तकः तस्य मध्ये वह्निधिका नियोद्राव्यवस्थितः
नीलदो यदमध्यस्था विद्युल्लेखे वपास्वरा निवारसूरवर्तन्मे वेदाभात्यातनोपमा तस्याचिगाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मा तदिवत्सकरेन्द्रसोऽक्षर परमस्वराड् पृथगं सत्यं परं ब्रह्मपुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेदम्यरूपाक्षं विश्वरूपाय वै नमः। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। सत्यनारायण स्वामिने नमः। पुनर्पूजार्थम् अर्घ्यं वाद्यम् आचमनीयं समर्पयामि। ओर्भवत्वः तत्सवितुरेण्यं मृतो देवस्य धीमहि योजना प्रचोदयात् देवतविदः प्रसवास्कन्दत्तेन मृञ्जामि अमृतो वस्त्रनमसि नारायणस्वामिनः महानैवेद्यं क्षीराप्रसादं निवेदयामि प्राणाय स्वाहा अपानाय स्वाहा यानाय स्वाहा उदानाय स्वाहा रमानाय स्वाहा ब्रह्मणे स्वनिवात्मनस्वाय इदं फलं मया देव स्थापितं पुरतस्तव तेन मे सफलावाप्तिः भवेत् जन्मनि जन्मनि। सत्यनारायण स्वामिने नमः। भोजनानन्तरं नानाविध फलं निवेदयामि ताम्बूलम् अक्षतानर्पयामि नृत्यं प्रदर्शयामि गीतं श्रावयामि सामरं वीजयामि आन्दोलिकां समर्पयामि समस्त राजोपचार पूजाम् अक्षतां समर्पयामि कर्पूरमङ्गल नीराञ्जनं दर्शयामि। ॐ राजाधिराजाय प्रसज्ञदायिने नमो वयं वै श्रवणाय कुर्महे मे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः। कर्पूरमङ्गलनीराजनं दर्शयामि नीराजनानन्तरम् आचमनीयं समर्पयामि रक्षान्तारयामि। सर्वेषां भक्तानां श्री सत्यनारायण स्वामी कृपाकटाक्षफलसिद्धिरस्तु। अपने मंत्रहीनं क्रियाहीनं भक्तिहीनं उदासनात् यच्चितन्तु मया देव परिपूर्णं तदस्तु ते कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। सर्वं श्री कृष्णार्पणमस्तु। सत्यनारायण स्वामिने नमः। प्रदक्षिण साष्टांग नमस्कारान् समर्पयामि। यानि यानि च पापानि जन्म जन्मान्तर कृतानि च तानि तानि विनश्यन्ति। प्रदक्षिण पदे पदे सत्यनारायण स्वामिने नमः। प्रदक्षिण साष्टांग नमस्कारान् समर्पयामि। ओम शतमानं भवति तदायुः पुरुषः सतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति। सत्यनारायण स्वामी कृपाकटाक्षफलसिद्धिरस्तु। सर्वेषां भक्तानां सकुटुम्बानां सर्वेषां भक्तानां सकुटुम्बानां क्षेमस्थैर्य वीर्य विजय अभय आरोग्य ऐश्वर्य अभिवृद्धिरस्तु। सर्वे जनाः सुखिनो भवन्तु समस्त सन्मङ्गलानि भवन्तु। स्वस्ति प्रजाभ्य परिपालयन्तां न्यायेन मार्गेण गम्येताः गोब्राह्मणेभ्य शुभमस्तु नित्यं। लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु।